हरि ओम। आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्जा हिरण्येन सविता रथेन देवो याति भुवनानि पश्यन् देयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरणमयवपुरधृतशङ्खचक्रः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चन्दनं समर्पयामि। श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। विलेपनार्थे चन्दनं समर्पयामि। चन्दनस्योपरि अलङ्कारार्थे अक्षतान् समर्पयामि। अहिरिव भोगैः पर्येति बाहुञ्जाया हेतिं परिबाधमानः हस्तगनो विश्वावयुनानि विद्वान् पुमान् पुमाग्नो सम्परिपादु विश्वताः। हरिधरां कुङ्कुमं सकलसौभाग्यद्रव्यं समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया ऋतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। सेवन्तिका बकुलचम्पकपाटलाब्जै पुन्नागजादिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमालतीभिः स्वां पूजयामि जगदीश्वर मे प्रसीद। ऋतुकालोद्भवपुष्पं समर्पयामि। सायङ्काले उपहारनैवेद्यं निवेदयामि।